श्रीमद्भगवद्गीते एतावद् अध्यायम् अक्षरब्रह्मयोगम् अर्जुनो वाचा किं तद्ब्रह्म किमत्यात्त्वं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधि अधियज्ञः कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयेणकाले च कथं सेनियतात्मभिः श्रीभगवान् उवाचा अक्षरं ब्रह्मपरमं स्वभावोत्यात्ममुच्यते विसर कर्म विसर्गकर्मसञ्चितः अधिभूतं क्षरो भावत्पुरुषच्छादिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेबरं यक्प्रयातिसमद्भावं यादिनास्यत्र संशयग यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेबरं तं तमेवैति कौन्तेय सदा भावभावितः तस्मात् सर्वेषु कालेषु मां च मय्यर्पितमनो मा संशयः अभ्यासयोगयुक्तेन सेदसा नान्यकामिना परमं पुरुषं दिव्यं यादिपातानुचिन्तयन् कविं पुराणमनुसासितार मनोरणीयं स मनुस्मरेत्यग सर्वस्य दातारमचिन्त्यरूप मादित्यवर्णं तमसपरस्तात् प्रयाणकाली मनसा सलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेत्य सम्य सतं परं पुरुषमुपैति दिव्यं यदक्षरं विदो वदन्ति विचन्ति यत्यतयो वीदरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते ते पदं शङ्कर तेन प्रवक्षी सर्वत्वाराणि संयम्य मनोकृति निर् निरुत्य च मूर्तन्यादायात्मन्यात्मन प्राणमास्तितो योगदायिनाम् ओमित्येकाक्षरं ब्रह्म व्याकरन् मामनुस्मरन् यक्प्रयाति त्यजन् देहं सयाति परमाङ्गतिम् अनन्यचेताक् सततं मां स्मरति नित्यच

तां देहोरात्रभितो जनाः अव्यक्तात् व्यक्तयक्सर्वात् प्रभवन्त्यगरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंचके भूतक्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वसत्पार्थः प्रभवत्यगरागमे परस्तस्मात्तु भावोऽन्यो यो व्यक्तो व्यक्तात् स न धनः यः सर्वेषु भूतेषु नच्यत्सू न विनच्छति आव्यक्तोर यं प्राप्य न निवर्तन्ते दत्ताम परमं मम पुरुषः स पात्र पक्त्या लभ्यस्त्वनन्यया यस्यान्तक्स्थानि भूतानि येन सर्वमितं ततं यत्र काले त्वन वृद्धिम् चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि तरदर्शभ अग्निर्ज्योतिरहक् शुक्लण्मासा उत्तरायणम् तत्र प्रयादा गच्छन्ति ब्रह्म ब्रह्म पितो जनाव रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनं तत्र चान्त्रमसं ज्योतिर्योगि प्राप्य निवर्तते शुक्लकृष्णे गतिहेते जगतः शाश्वते मते गेगया यात्य नवृद्धि मन्यया वर्तते पुनः नैते श्रुतिपार्थ जानन् योगी मुह्यति गच्छन् तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव तानेषु यत् पुण्यबलप्रदिष्टम् अत्येति तत्सर्वमिदं पितित्वा योगी परं स्थानमुभैदिसात्यं इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नमः अष्टमोऽध्यायग